ॐ यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। মধ্যস্তরীয় সংস্কৃত ভাষা শিক্ষার এই ক্লাসে সকলকে স্বাগত জানাই। এই ক্লাসে মূলত আমরা সংস্কৃত যন্ত্রের অভ্যাস করে থাকি। আগের দিনের ক্লাসে আমরা অনেকটা এগিয়ে গেছি। সুপর্ণা আর দেবিকা ছিল, বাকি তিনজনের বিশেষ কারণে ওরা থাকতে পারেনি। তো তোমাদেরকেও যেটা আমরা পড়েছি সেটা এই ক্লাসে করাতে হবে, নাহলে তোমরা পিছিয়ে পড়বে। তার আগে সুপর্ণা, আমি দুটো শব্দরও মুখস্থ করে আসতে বলেছিলাম। ইয়োষিত শব্দ, তকারান্ত স্ত্রীলিঙ্গ ইয়োষিত শব্দ, আর তকারান্ত পুল্লিঙ্গ ভগবত শব্দ। তুমি কি মুখস্থ করে এসছো? সুপর্ণা, তুমি শুনতে পাচ্ছ? আহ, কণ্ঠস্থীকৃतं वा? आं महोदय। तर्हि वदतु, योषित् शब्दं वदतु पूर्वं। तकारान्त पुंलिङ्गः योषित् शब्दः। स्त्रीलिङ्गशब्दः अयम्। योषित् शब्दः स्त्रीलिङ्गशब्दः, न तु पुल्लिङ्गः। तकारान्तः स्त्रीलिङ्गः योषित् शब्दः। योषितौ योषितः, योषितौ योषितः। योषित् योषितौ योषितः, योषितं योषितौ योषितः। योषितं योषितौ योषितः, योषिता योषित्वां योषिद्भिः, योषिते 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 योषिद्भ्यां योषिद्भः, योषितः योषिद्भ्यां योषिद्भः, योषितः योषितो योषितां योषिति योषितः योषित्सु, हे योषित हे योषितौ हे योषितः। তারপরে ভগবত শব্দ। বলো। भगवान् भगवन्तौ भगवन्तः, भगवन्तं भगवन्तौ भगवतः, भगवते भगवद्भ्यां भगवता भगवता भगवते चतुर्थी, आगे तृतीया। तृतीया আমাদের ভালো করে না মুখস্থ হয়নি, এটা দেখা হয়নি সেরকম। ঠিক আছে, পরের দিন তাহলে করে এসো এটা। দেবিকা, তুমি দুটো শব্দ মুখস্থ করেছো? বলো। व्यञ्जनान्त तकारान्त स्त्रीलिङ्गशब्दः योषित् योषितो योषितः योषितं योषितो योषितः योषिताः योषिताभ्यां। বিসর্গ নেই, বিসর্গ নেই। योषिता योषिताः নয়। योषिता योषिता योषिताभ्यां योषिद्भ्यां योषितभ्यां योषिद्भिः योषिते योषितभ्यां योषितभ्यः योषितः योषिताभ्यां योषितभ्यां योषितभ्यः योषितः योषितोः
योषितान योषिताम योषिति योषितोः योषित्सु हे योषित हे योषितो हे योषितः ठीक। তারপর পরবর্তী শব্দ परवर्ती शब्दः केन प्रकारेण यत् पुंलिंग शब्द भगवत शब्द तकारान्तः पुल्लिङ्गः भगवत् शब्दः दकारान्तः पुंलिंग शब्दः भगवत् शब्दः भगवान् भगवन्तो भगवन्तः भगवन्त भगवन्तो भगवन्तः भगवता भगवन्तं भगवन्तौ भगवन्तः भगवतः भगवतः द्वितीया बहुवचने भगवतः भगवतः भगवता भगवतः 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 भगवद्भ्यां भगवद्भिः भगवते भगवत् भगवते भगवद्भ्यां भगवद्भिः भगवतः भूल होच्छे प्रमादो भवति पुनः वदतु आरम्भतः पुनः वदतु भगवान् भगवन्तौ भगवन्तः भगवन्तं भगवन्तौ भगवतः भगवतः भगवान् भगवता भगवता भगवत् द्वितीया एकवचने भगवता विसर्गः नास्ति तत्र तयाकारः तयाकारः तय आकार संस्कृते संस्कृतभाषाया के किं भवति भगवता बङ्गभाषाया अहं वदामि भगवतय आकार संस्कृतभाषाया केन प्रकारेण वदामि भगवतय आकार आकारः इति उच्यते आकारः त आ इत्येव त आ कारः इत्यस्य अपेक्षा नास्ति त आ एवं अस्तु त आ भगवत आ भगवता भगवद्भ्यां भगवद्भिः भगवते भगवद्भ्यां भगवद्भिः भगवद्भ्यः भगवते भगवद्भ्यां भगवद्भ्यः भगवद्भ्यः भगवतः भगवद्भ्यां भगवद्भिः भगवद्भ्यः भगवद्भ्यः भगवतः भगवतोः भगवद्भ्यां भगवतां भगवतां भगवती भगवतोः भगवत्सु भगवन् भगवन्तो भगवन्तः इतोपि सम्यक्तया कण्ठस्थीकरणं कर्तव्यं प्रमादाः भवन्ति अस्तु इदानीं पूर्वस्मिन् दिवसे वर्गं प्रति याः नागतवत्यः ताः प्रति उच्यते तत्र अस्माभिः तत्र सुपर्णया देविकया च ईकारान्तस्त्रीलिङ्गस्य यदस्ति भगिनी इत्यनेन आरभ्यते पुनः साधुः इत्यनेन दारु इत्यनेन तत्सर्वं तैः ताभ्याम् उक्तमस्ति भवतीभिरपि वक्तव्यम् अस्तु अद्य अहं ततः पूर्वस्मिन् दिवसे वर्गे तद् भगिनी भाषते इत्यादि अहम् उक्तवान् कथं वक्तव्यमिति अहम् उक्तवान् पुनः अभ्यासं कर्तुमपि उक्तवान् गृहे अभ्यासः क्रियताम् इत्यपि उक्तवान् भवत्यः अभ्यासं कृतवत्यः खलु अस्तु दीपान्विता वदतु भगिनी भाषते इत्यादि अष्टोत्तर
शतवाक्यानि यानि भवन्ति तानि वदतु। भगिनी भाषते वाणी भगिनी भाषते वाण्यो भगिनी भाषते वाणीः भगिनो भाषते वाणी भगिनो भाषते भाषते वाण्यो भगिनो भाषते भगि भगिनौ न भगिन्यौ। भगि भगिन्यो भगिन्यो भाषते वाणी भगिन्यो भाषते वाण्यो भगिन्यो भाषते वाणीः भगिन्यः भाषन्ते वाणी भगिन्यः भाषन्ते वाण्यो भगिन्यः भाषन्ते वाणीः भगिनी भाषते भारत्या भगिनी भाषते भारतीभ्यां भगिनी भाषते भारतीभ्यः भगिन्यो भाषते भारत्या भगिन्यो भाषते भारतीभ्यां भगिन्यो भाषते भारतीभ्यः भगिन्यः भाषन्ते भारत्या भगिन्यः भाषन्ते भारतीभ्यां भगिन्यः भाषन्ते भारतीभ्यः भगिनी चतुर्थी चतुर्थी भगिनी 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 ददाति जनन्या चतुर्थी किं भवति? भगिनी ददाति भगिनी ददाति जनन्यै सम्यक्। भगिनी ददाति जननीभ्यां भगिनी ददाति जननीभ्यः जननीभ्यः भगिन्यो दत्तः जनन्यो भगिन्यो दत्तः जननीभ्यां भगिन्यो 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 दत्तः जननीभ्यां भगिन्यो दत्तः जननीभ्यः भगिन्यः ददति जनन्यै भगिन्यः ददति जननीभ्यां भगिन्यः ददति जननीभ्यः भगिनी आददाति जनन्याः भगिनी आददाति जननीभ्यां भगिनी आददाति जननीभ्यः भगिन्यो आदत्तः जनन्याः भगिन्यो भगिन्यो आदत्तः जननीभ्यां भगिन्यो
आदत्तः जननीभ्यः भगिनी भगिन्यः आददति जनन्याः भगिन्यः आददति जननीभ्यां भगिन्यः आददति जननीभ्यः भगिनी भाषणं करोति वाण्याः वाण्याः भगिनी भाषणं करोति वाण्याः भगिनी भाषणं किञ्चित् वेगेन करोति वदतु, किञ्चित् शीघ्रं वाण्याः वदतु, बहु किञ्चित् शीघ्रं वदतु। भगिनी भगिनी भाषणं करोति वाण्यो भगिनी भाषणं करोति वाणीनां भगिनी भाषणं कुरुत भगिन्यौ भाषणं कुरुत वाण्याः भगिन्यौ भाषणं कुरुत वाण्यः भगिन्यौ भाषणं कुरुतः वाणिनां भगिन्यः भाषणं कुर्वन्ति वाण्याः भगिन्यः भाषणं कुर्वन्ति वाण्यः भगिन्यः भाषणं कुर्वन्ति वाणिनां भगिनी भगिनी भाषते अटव्यां भगिनी भाषते अटव्यो भगिनी भाषते अटवीषु भगिन्यौ भाषते अटव्यां भगिन्यौ भाषते अटव्यो भगिन्यौ भाषते अटवीषु भगिन्यः भाषन्ते अटव्यां भगिन्यः भाषन्ते अटव्यो भगिन्यः भाषन्ते अटवीषु ततः परं वाणी भाष्यते वाणी भाष्यते भगिन्या वाणी भाष्यते भगिन्यो वाणी भाष्यते भगिनीभिः वाण्यो भाष्यते भगिन्यो वाण्यो भाष्यते भगिन्या वाण्यो भाष्यते भाष्येते वाण्यो भाष्येते वाण्यो भाष्यते भगिनीभ्यां वाण्यो भाष्यते भगिनीभिः वाण्याः भाष्यन्ते वाण्याः भाष्यन्ते भगिन्याः वाण्याः भाष्यन्ते वाण्याः भाष्यन्ते भगिनीभ्यां वाण्याः भाष्यन्ते भगिनीभिः
वाणी वाणी भाषिता भगिन्या वाणी भाषिता भगिनीभ्यां वाणी भाषिता भगिनीभिः वाण्यो भाषिते भगिन्या वाण्यो भाषिते भगिनीभ्यां वाण्यो भाषिते भगिनीभिः वाण्य वाण्यः भाषिताः भगिन्या वाण्यः भाषिते भगिन्याः वाण्यो भाषिते वाण्यः भगिनीभिः भाषिताः द्विवचन। वाण्यः हम्म, वाण्यः भाषिताः भगिन्या वाण्यः भाषिताः भगिनी वाण्याः वाण्यः भाषिताः भगिनीभ्यां वाण्यः भाषिताः भगिनीभिः वाणी भाषणीया भगिन्या वाणी भाषणीया भगिनीभ्यां वाणी भाषणीया भगिनीभिः वाण्यो भाषणीये भगिन्या वाण्यो भाषणीये भगिनीभ्यां वाण्यो भाषणीये भगिनीभिः वाण्यः भाषणीयाः भगिन्या वाण्यो वाण्यः भाषणीयाः भगिन्या वाण्यः भाषणीयाः भगिनीभ्यां वाण्यः भाषणीयाः भगिनीभिः वाणी भाष्यमाणा अस्ति भगिन्या वाणी भाष्यमाणा अस्ति भगिन्यो वाणी भाष्यमाणा अस्ति भगिनीभिः वाण्यो भाष्यमाणे स्तः भगिन्या वाण्यो भाष्यमाणे स्तः भगिनीभ्यां वाण्यो भाष्यमाणे स्तः भगिनीभिः वाण्यः भाष्यमाणाः सन्ति भगिन्या वाण्यः भाष्यमाणाः सन्ति भगिनीभ्यां वाण्यः भाष्यमाणाः सन्ति भगिनीभिः वाणी भाष्यमाणे भाषमाना वाणी भाषमाना भाष्यमाणा कर्तरि शानच् कर्मणि शानस्तु वाणी जातम् इदानीं कर्ता कः अत्र कर्ता कः अस्मिन् वाक्ये अत्र भवति तत्र कर्ता कः भगिनी भगिनी तर्हि भगिनी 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 भाषन्ति भाषमाणा भगिनी भाषमाणा अस्ति वाणी भगिनी भाषमाणा अस्ति वाणी भगिनी भाषमाणा अस्ति वाणी सम्यक् भगिन्यो भगिन्यो भाषमाणे स्तः वाणी भगिन्यो भाषमाणे स्तः वाण्यो भगिनी भाषमाणे स्तः वाणी भगिन्यः
भाषमाणाः सन्ति वाणी भगिन्यः भाषमाणाः सन्ति वाण्यौ भगिन्यः भाषमाणाः सन्ति वाणीः भगिनी भगिनी भाषितो इति वाणी भगिनी भाषितवती वाण्यौ भगिनी भाषितवती वाण्यः भगिन्यौ भाषितवन्त्यः भगिन्यौ भाषितवन्त्यौ वन्त्यौ नয় वत्यौ भाषित वत्यौ वत्यौ भगिन्यौ भाषितवत्यौ वाणी भगिन्यौ भाषितवत्यौ वाण्यौ भगिन्यौ भाषितवत्यौ वाणीः भगिन्यः भाषितवत्यः वाणी भगिन्यः भाषितवत्यः वाण्यौ भगिन्यौ भाषितवत्यः वाणीः वाणी ঠিক আছে। তো এত আস্তে আস্তে বললে হবে না, আরেকটু স্পিডে বলতে হবে। খুবই আস্তে আস্তে বলা হচ্ছে। 108টা বাক্য বলতে অনেকটা সময় লেগে গেল। अस्तु सुपर्णा भवती एकवारं वदतु। जयश्री पुनः अंकिता भवत्यौ शृणुताम्। कथं सा वदति तथा शीघ्रं स्पष्टतया वक्तव्यमस्ति। एवं समयमेवम् एकं वक्तुं तत्र 20 निमेषाः स्वीक्रियते चेत् न भवति, किञ्चित् शीघ्रतया वक्तव्यम्। सुपर्णा भवती एकवारं वदतु, एवं भाषित भगिनी इत्यादि भवत्यौ शृणुताम्। अस्तु, वदतु भवती। भगिनी भाषते वाणी भगिनी भाषते वाण्यौ भगिनी भाषते वाणीः भगिन्यौ भाषते वाणी भगिन्यौ भाषते वाण्यौ भगिन्यौ भाषते वाणीः भगिन्यः भाषन्ते वाणीं भगिन्यः भाषन्ते वाण्यौ भगिन्यः भाषन्ते वाणीः भगिनी भाषते भारत्या भगिनी भाषते भारतीभ्यां भगिनी भाषते भारतीभिः भगिन्यौ भाष्यते भारत्या भगिन्यौ भाष्यते भारतीभ्यां भगिन्यौ भाष्यते भारतीभिः भगिन्यः भाषन्ते भारत्या भगिन्यः भाषन्ते भारतीभ्यां भगिन्यः भाषन्ते भारतीभिः भगिनी ददाति जनन्यै भगिनी ददाति जननीभ्यां भगिनी ददाति जननीभ्यः भगिन्यौ दत्तः जनन्यै भगिन्यौ दत्तः जननीभ्यां भगिन्यौ दत्तः जननीभ्यः भगिन्यः ददति जनन्यै भगिन्यः ददति जननीभ्यां भगिन्यः ददति जननीभ्यः भगिनी ददाति जनन्याः भगिनी ददाति जननीभ्यां भगिनी ददाति जननीभ्यः भगिन्यौ दत्तः जनन्याः भगिन्यौ दत्तः जननीभ्यां भगिन्यौ दत्तः जननीभ्यः भगिन्यः ददति जनन्याः भगिन्यः ददति जननीभ्यां भगिन्यः ददति जननीभ्यः भगिनी भाषणं करोति वाण्याः भगिनी भाषणं करोति वाण्योः भगिनी भाषणं करोति वाणीनां भगिन्यौ भाषणं कुरुतः वाण्याः भगिन्यौ भाषणं कुरुतः वाण्योः भगिन्यौ भाषणं कुरुतः वाणीनां भगिन्यः भाषणं कुर्वन्ति वाण्याः भगिन्यः भाषणं कुर्वन्ति वाण्योः भगिन्यः भाषणं कुर्वन्ति वाणीनां भगिनी भाषते अटव्यां भगिनी भाषते अटव्योः भगिनी भाषते अटवीषु भगिन्यौ भाष्यते अटव्यां भगिन्यौ भाष्यते अटव्योः भगिन्यौ भाष्यते अटवीषु भगिन्यः भाषन्ते अटव्यां भगिन्यः भाषन्ते अटव्योः भगिन्यः भाषन्ते अटवीषु वाणी भाष्यते भगिन्या वाणी भाष्यते भगिनीभ्यां वाणी भाष्यते भगिनीभिः
वाण्यौ भाष्यते भगिन्या वाण्यौ भाष्यते भगिनीभ्यां वाण्यौ भाष्यते भगिनीभिः वाण्यः भाष्यन्ते भगिन्या वाण्यः भाष्यन्ते भगिनीभ्यां वाण्यः भाष्यन्ते भगिनीभिः वाणी भाषिता भगिन्या वाणी भाषिता भगिनीभ्यां वाणी भाषिता भगिनीभिः वाण्यौ भाषिते भगिन्या वाण्यौ भाषिते भगिनीभ्यां वाण्यौ भाषिते भगिनीभिः वाण्यः भाषिताः भगिन्याः वाण्यः भाषिता भगिन्या वाण्यः भाषिता भगिनीभ्यां वाण्यः भाषिता भगिनीभिः वाणी भाषणीया भगिन्या वाणी भाषणीया भगिनीभ्यां वाणी भाषणीया भगिनीभिः वाण्यौ भाषणीय भगिन्या वाण्यौ भाषणीय भगिनीभ्यां वाण्यौ भाषणीय भगिनीभिः वाण्यः भाषणीयाः भगिन्या वाण्यः भाषणीयाः भगिनीभ्यां वाण्यः भाषणीयाः भगिनीभिः वाणी भाष्यमाना अस्ति भगिन्या वाणी भाष्यमाना अस्ति भगिनीभ्यां वाणी भाष्यमाना अस्ति भगिनीभिः वाण्यौ भाष्यमाने स्तः भगिन्या वाण्यौ भाष्यमाने स्तः भगिनीभ्यां वाण्यौ भाष्यमाने स्तः भगिनीभिः वाण्यः भाष्यमानाः सन्ति भगिन्या वाण्यः भाष्यमानाः सन्ति भगिनीभ्यां वाण्यः भाष्यमानाः सन्ति भगिनीभिः भगिनी भाष्यमाणा अस्ति वाणीं भगिनी भाष्यमाणा अस्ति वाण्यौ भगिनी भाष्यमाणा अस्ति वाणीः भगिन्यौ भाष्यमाने स्तः वाणीं भगिन्यौ भाष्यमाणे स्तः वाण्यौ भगिन्यौ भाष्यमाने स्तः वाणीः भगिन्यः भाष्यमाणाः सन्ति वाणीं भगिन्यः भाष्यमाणाः सन्ति वाण्यौ भगिन्यः भाष्यमाणाः सन्ति वाणीः भगिनी भाषितवती वाणीं भगिनी भाषितवती वाण्यौ भगिनी भाषितवती वाणीः भगिनी भाषितवत्यो वाणीं भगिनी भाषितवत्यो वाण्यः वाण्यौ भगिनी भाषितवत्यो वाणीः भगिन्यः भाषितवत्यः वाणीं भगिन्यः भाषितवत्यः वाण्यौ भगिन्यः भाषितवत्यः वाणीः श्रुतं वा कथं शीघ्रमुक्तं स्पष्टतया उक्तं तथा वक्तव्यमस्ति बहु समयः न स्वीकर्तव्यः अस्तु इदानीं जयश्री वदतु भगिनी भाषते वाणीं भगिनी भाषते वाण्यौ भगिनी भाषते वाणीः भगिन्यौ भाषते वाणीं भगिन्यौ वाण्यौ भगिन्यौ भाषते वाणीः भगिन्यः भाषन्ते वाणीं भगिन्यः भाषन्ते वाण्यौ भगिन्यः भाषन्ते वाणीः भगिनी भाषते भारत्या भगिनी भाषते भारतीभ्यां भगिनी भाषते भारतीभिः भगिन्यौ भाषते भारतीय भगिन्यौ भाषते भारतीभ्यां भगिन्यौ भाषते भारतीभिः भगिन्याः भाषन्ते भारत्या भगिन्याः भाषन्ते भारतीभ्यां भगिन्याः भाषन्ते भारतीभिः भगिनी ददाति जनन्यै भगिनी ददाभ्यां भगिनी ददाति जननीभ्यः भगिन्यौ दत्तः जनन्यै भगिन्यौ दत्तः जननीभ्यां भगिन्यौ दत्तः जननीभ्यः भगिन्याः ददाति जनन्यै भगिन्यः ददाति जननीभ्यां भगिन्याः ददाति जननीभ्यः भगिनी आददाति जनन्याः भगिनी आददाति भगिनी आददाति जननीभ्यः भगिन्यौ आदत्तः जनन्याः भगिनी आदत्तः जननीभ्यः आदत्तः जननीभ्यां भगिन्याः आददाति भगिन्यः आददाति जननीभ्यां भगिन्याः आददाति जननीभ्यः भगिनी भाषणं करोति वाण्यः भगिनी भाषणं करोति भगिन्यौ भाषणं कुरुतान्यौ भाषणं कुरुतः भगिन्यौ भाषणं कुरुतः भगिन्यां कुर्वन्यः भगिन्याः भाषणं कुर्वन्ति वाण्यः भगिन्याः भाषणं भगिनी
न श्रूयते किंचित कर्तनं भवति मध्ये मध्ये। भगिनी भाषते अटव्यम् इत्येतत् पुनः वदतु। भगिनी भाषते अटव्यं भगिनी भाषते अटव्यं भगिनी भाषते अटवीषु भगिन्यौ भाषते अटव्यं भगिन्यौ भाषते अटव्यः भगिन्यौ भाषते अटवीषु भगिन्यः भाष अटव्यं भगिन्यः भाषन्ते अटव्यः भगिन्यः भाषन्ते अटवीषु वाणी भाष्यते भगिन्या वाणी भाष्यते भगिनीभ्यां वाणी भाष्यते भगिनीभिः वाण्यस्येते भगिन्यो भाष्यते भगिनीभ्यां वाण्यो भाष्यते भगिनीभिः वाण्यः भाष्यन्ते भगिन्या वाण्यः भाष्यन्ते भगिनीभ्यः वाण्यः भाष्यन्ते भगिनीभिः वाणी भाषिता भगिन्या वाणी भाषिता भगिनीभ्यां वाणी भाषिता भगिनीभिः वाण्यो भाषिते भगिन्या वाण्यो भाषिते भगिनीभ्यां वाण्यो भाषिते भगिनीभिः वाण्यः भाषिताः भगिन्या वाण्यः भाषिताः भगिनीभ्यां वाण्यः भाषिताः भगिनीभिः वाणी भाषणीया भगिन्या वाणी भाषणीया भगिनीभ्यां वाणी भाषणीया भगिनीभिः वाण्यो भाषणीये भगिन्या वाण्यो भाषणीये भगिनीभ्यां वाण्यो भाषणीये भगिनीभिः भूल बोललाम ना क्या वाण्याः भाषणीयाः भगिन्या वाण्याः भाषणीयाः भगिन्या वाण्याः भाषणीयाः भगिनीभ्यां वाण्याः भाषणीयाः भगिनीभिः वाणी भाष्यमाना अस्ति भगिन्या वाणी भाष्यमाना अस्ति भगिनीभ्यां वाणी भाष्यमाना अस्ति भगिनीभिः वाण्यो भाष्यमाने ताः भगिन्या वाण्यो भाष्यमाने ताः भगिनीभ्यां वाण्यो भाष्यमाने ताः भगिनीभिः वाण्याः भाष्यमानाः सन्ति भगिन्या वाण्याः भाष्यमानाः सन्ति भगिनीभ्यां वाण्याः भाष्यमानाः सन्ति भगिनीभिः भगिनी भाषमाना अस्ति वाणीं भगिनी भाषमाना अस्ति वाण्यो भगिनी भाषमाना अस्ति वाणीः भगिन्यौ भाषमाने स्तः वाणीं भगिन्यौ भाषमाने स्तः वाण्यो भगिन्यौ भाषमाने स्तः वाणीः भगिन्याः भाषमानाः सन्ति वाणीं भगिन्याः भाषमानाः सन्ति वाण्यो भगिन्याः भाषमानाः सन्ति वाणीः भगिनी भाषितवती वाणीं भगिनी भाषितवती वाण्यो भगिनी भाषितवती वाण्यः भगिन्यो भाषितवत्यो वाणीं भगिन्यो भाषितवत्यो वाण्यो भगिन्यो भाषितवत्यो वाणीः भगिन्याः भाषितवत्याः वाणीं भगिन्याः भाषितवत्याः वाण्यो भगिन्याः भाषितवत्याः वाणीः। बहु सम्यक् उक्तं, सम्यक्, एतादृशं वक्तव्यम्। इदानीम् अंकिता वदतु। भगिनी भाषते वाणीं भगिनी भाषते वाण्यो भगिनी भाषते वाण्यः भगिन्यो भाषते वाणीं भगिन्यो भाषते वाण्यो भगिन्यो भाषते वाणीः भगिन्यः भाषन्ते वाणीं भगिन्यः भाषन्ते वाण्यो भगिन्यः भाषन्ते वाणीः। भगिनी भाषते भारत्या भगिनी भाषते भारतीभ्यां भगिनी भाषते भारतीभिः भगिन्यौ भाषते भारत्या भगिन्यौ भाषते
भारतीभ्यां भगिन्यौ भाषते भारतीभिः भगिन्यः भाषन्ते भारतीय भगिन्यः भाषन्ते भारतीभ्यां भगिन्यः भाषन्ते भारतीभिः भगिनी ददति जनन्यै भगिनी ददति जननीभ्यां भगिनी ददति जननीभ्यः ददाति ददाति भगिनी ददाति भगिनी ददाति ददति जनन्यै भगिनी ददाति जननीभ्यां भगिनी ददाति जननीभ्यः भगिन्यौ दत्तः जनन्यै भगिन्यौ दत्तः जननीभ्यां भगिन्यौ दत्तः जननीभ्यः भगिन्यः ददति जनन्यै भगिन्यः ददति जननीभ्यां भगिन्यः ददति जननीभ्यः भगिनी आददाति जनन्याः भगिनी आददाति जननीभ्यां भगिनी आददाति जननीभ्यः भगिन्यौ आदत्तः जनन्यः भगिन्यौ आदत्तः जननीभ्यां भगिन्यौ आदत्तः जननीभ्यः भगिन्यः आददति जनन्याः भगिन्यः आददति जननीभ्यां भगिन्यः आददति जननीभ्यः भगिनी भाषणं करोति बाण्याः भगिनी भाषणं करोति बाण्यः भगिनी भाषणं करोति बाणीनां भगिन्यः भाषणं कुरुतः बाण्याः भगिन्यः भाषणं कुरुतः बाण्यः भगिन्याः भाषणं कुरुतः बाणीनां भगिन्यः भाषणं कुर्वन्ति बाण्याः भगिन्यः भाषणं कुर्वन्ति बाण्यः भगिन्यः भाषणं कुर्वन्ति बाणीनां भगिनी भाषते अटव्यां भगिनी भाषते अटव्यः भगिनी भाषते अटवीषु भगिन्यौ भाषते अटव्यां भगिन्यौ भाषते अटव्यः भगिन्यौ भाषते अटवीषु भगिन्यः भाषन्ते अटव्यां भगिन्यः भाषन्ते अटव्यः भगिन्यः भाषन्ते अटवीषु बाणी भाष्यते भगिन्या बाणी भाष्यते भगिन्यः बाणी भाष्यते बाणी भाष्यते भगिनीभिः बाण्यौ भाष्यते भगिन्या बाण्यौ भाष्यते भगिनीभ्यां बाण्यौ भाष्यते भगिनीभिः बाण्यः भाष्यन्ते भगिन्या बाण्यः भाष्यन्ते भगिनीभ्यां बाण्यः भाष्यन्ते भगिनीभिः वाणी भाषिता भगिन्या बाणी भाषिता भगिनीभ्यां बाणी भाषिता भगिनीभिः बाण्यः बाण्यौ भाषिते भगिन्या बाण्यौ भाषिते भगिनीभ्यां बाण्यौ भाषिते भगिनीभिः वाण्यः भाषिताः भगिन्या बाण्यः भाषिताः भगिनीभ्यां बाण्यः भाषिताः भगिनीभिः बाणी भाषुण्या
भगिन्या बाणी भाषुण्या भगिनीभ्यां बाणी भाषुण्या भगिनीभिः वाण्यो वाण्यो भाषुण्ये भगिन्या बाण्यो भाषुण्ये भगिनीभ्यां बाण्यो भाषुण्ये भगिनीभिः बाण्यः भाषुण्याः भगिन्या बाण्यः भाषुण्याः भगिनीभ्यां बाण्यः भाषुण्याः भगिनीभिः बाणी भाष्यमाणा भगिन्यां बाणी भाष्यमाणा भगिनीभ्यां बाणी भाष्यमाणा भगिनीभिः बाण्यो बाण्यो भाष्यमाणे भगिन्या बाण्यो भाष्यमाणे भगिनीभ्यां बाण्यो भाष्यमाणे भगिनीभिः बाण्यः भाष्यमाणाः भगिन्या बाण्यः भाष्यमाणाः भगिनीभ्यां बाण्यः भाष्यमाणाः भगिनीभिः भगिनी भाषमाणा बाणीं भगिनी भाषमाणा बाण्योः भगिनी भाषमाणा भाषमाणा बाण्यौ बाण्यो भगिनी भाषमाणा बाणीः भगिन्यो भाष्यमाण्यो भगिन्यौ भगिन्यो भाष्यमाण्यो बाणी भाषमाणे भाष्यमाणे भगिन्यो भाष्यमाणे बाणीं भगिन्यो भाष्यमाणे बाण्यं भगिनी भाष्यमाणे बाणीः भगिन्यः भाषमाणाः बाणीं भगिन्यः भाषमाणाः बाण्यो भगिन्यः भाषमाणाः बाणीः भगिनी भाषितवती बाणीं भगिनी भाषितवती बाण्यो भगिनी भाषितवती बाणीः भगिन्यो भाषितवत्यौ बाणीं भगिन्यो भाषितवत्यौ भाषितवत्यौ बाणीं भगिन्यो भाषितवत्यौ बाण्यो भगिन्यो भाषितवत्यौ बाणीः भगिन्यः भाषितवत्यः बाणीं भगिन्यः भाषितवत्यः बाण्यो भगिन्यः भाषितवत्यः बाणीः सम्यक् इतोपि किञ्चित् सम्यक्तया वक्तव्यम् अस्तु। इतः परम् साधु याति तरुम् इति अस्ति। तत्पूर्वस्मिन् दिवसे ते उक्तवत्यौ देविका भवती पुनः वदतु एकवारं। अंकिता दीपान्विता जयश्री भवत्यः सम्यक्तया शृण्वन्तु सा कथं वदति इति। तथा स्पष्टतया शीघ्रं वक्तव्यं। सम्यक्तया शृण्वतु, बहु समयः न दीयते, शीघ्रं वक्तव्यम्। इदानीं सा वदति तत् सम्यक्तया शृणोतु। अस्तु, देविका वदतु। साधु याति तरुम् इति वाक्यं वदामि। आमामाम्। साधुः याति तरुं साधुः याति तरुं साधुः याति तरुन् साधु यातः तरुं साधु यातः तरुं साधु यातः तरुं साधवः यान्ति तरुं साधवः यान्ति तरुं
साधवः यान्ति तरुन् साधुः याति सेतुना साधुः याति सेतुभ्यां साधुः याति सेतुभिः साधु यातः सेतुना साधु यातः सेतुभ्यां साधु यातः सेतुभिः साधवः यान्ति सेतुना साधवः यान्ति सेतुभ्यां साधवः यान्ति सेतुभिः साधुः ददाति गुरवे साधुः ददाति गुरुभ्यां साधुः ददाति गुरुभ्यः साधु दत्तः गुरवे साधुः दत्तः गुरुभ्यां साधु दत्तः गुरुभ्यः साधवः ददाति गुरवे साधवः ददाति गुरुभ्यां साधवः ददाति साधवः ददति साधवः ददति साधवः ददति गुरवे साधवः ददति गुरुभ्यां साधवः ददति गुरुभ्यः साधुः आददाति गुरोः साधुः आददाति गुरुभ्यां साधुः आददाति गुरुभ्यः साधु आदत्तः गुरोः साधु आदत्तः गुरुभ्यां साधु आदत्तः गुरुभ्यः साधवः आददति गुरोः साधवः आददति गुरुभ्यां साधवः आददति गुरुभ्यः साधु यानं करोति तरोः साधु यानं करोति तरोः साधु यानं करोति तरूणां साधु यानं कुरुतः तरोः साधु यानं कुरुतः तरोः साधु यानं कुरुतः तरूणां साधव यानं कुर्वन्ति तरोः साधव यानं कुर्वन्ति तरोः साधव यानं कुर्वन्ति तरूणां साधु याति मरौ साधु याति मर्वोः साधु याति मरुषु साधु यातः मरौ साधु यातः मरुः साधु यातः मरुषु साधव यान्ति मरौ साधव यान्ति मरुः साधव यान्ति मरुषु तरुः यायते साधुना तरुः यायते साधुभ्यां तरुः यायते साधुभिः यायते साधुना तरुः यायते साधुभ्यां तरुः यायते साधुभिः तरवः यायन्ते साधुना तरवः यायन्ते साधुभ्यां तरवः यायन्ते साधुभिः तरुः याता साधुना तरुः याता साधुभ्यां तरुः याता साधुभिः तरुः यातौ साधुना तरुः यातौ साधुभ्यां तरुः यातौ साधुभिः तरवः याताः साधुना तरवः याताः साधुभ्यां तरवः याताः साधुभिः तरुः यानीयः साधुना तरुः यानीयः साधुभ्यां तरुः यानीयः साधुभिः तरुः यानीयौ साधुना तरुः यानीयौ साधुभ्यां तरुः यानीयौ साधुभिः तरवः यानीयाः साधुना तरवः यानीयाः साधुभ्यां तरवः यानीयाः साधुभिः तरुः यायमानः अस्ति साधुना तरुः यायमानः अस्ति साधुभ्यां तरुः यायमानः अस्ति साधुभिः तरुः यायमानौ स्तः साधुना तरुः यायमानौ स्तः साधुभ्यां तरुः यायमानौ स्तः साधुभिः तरवः यायमानाः सन्ति साधुना तरवः यायमानाः सन्ति साधुभ्यां तरवः यायमानाः सन्ति साधुभिः साधुः यान् अस्ति तरुः साधुः यान् अस्ति तरुः साधुः यान् अस्ति तरुः साधु यान्तौ स्तः तरुन् साधु यान्तः स्तः तरुः साधु यान्तौ स्तः तरुन् साधवः यान्तः सन्ति तरुः साधवः यान्तः सन्ति तरुः साधवः यान्तः सन्ति तरुन् साधु यतवान तरुण साधु यतवान तरुण साधु यतवान तरुण साधु यातवन्तौ तरुण साधु यातवन्तौ तरुण साधु यातवन्तौ तरुण साधवः यातवन्तः तरुण साधवः यातवन्तः तरुण साधवः यातवन्तः तरुण बहु सम्यक् श्रुतं खलु सर्वाभिः एतादृशं वक्तव्यम् इदानीम् इदमेव जयश्री वदतु साधुः याति तरुण साधुः याति तरुः साधुः याति तरुण साधु यतः तरुण साधु यतः तरुः साधु यतः तरुण साधवः यान्ति तरुण साधवः यान्ति तरुः साधवः यान्ति तरुण
साधुः यति सेतूना साधुः यति सेतुभ्यं साधुः यति सेतुभिः साधु यतः सेतूना साधु यतः सेतुभ्यं साधु यतः सेतुभिः साधवः यन्ति सेतूना साधवः यन्ति सेतुभ्यं साधवः यन्ति सेतुभिः साधुः ददाति गुरवे साधुः ददाति गुरुभ्यं साधुः ददाति गुरुभ्यः साधु दत्तः गुरवे साधु दत्तः गुरुभ्यं साधु दत्तः गुरुभ्यः साधवः ददाति गुरवे साधवः ददाति गुरुभ्यं साधवः ददाति गुरुभ्यः साधुः आददाति गुरोः साधुः आददाति गुरुभ्यं साधुः आददाति गुरुभ्यः साधु आदत्तः गुरोः साधु आदत्तः गुरुभ्यं साधु आदत्तः गुरुभ्यः साधवः आददाति गुरोः साधवः आददाति गुरुभ्यं साधवः आददाति गुरुभ्यः साधुः यानं करोति तरोः साधुः यानं करोति साधुः यानं करोति तर्वः साधुः यानं करोति तरूणां साधु यानं कुरुतः तर्वः तरोः साधु यानं कुरुतः तर्वः साधु यानं कुरुतः तरूणां साधवः यानं कुर्वन्ति तरोः साधवः यानं कुर्वन्ति तर्वः साधवः यानं कुर्वन्ति तरूणां साधुः याति मरौ साधुः याति मर्वः साधुः याति मरुषु साधु यतः मरौ साधु यतः मर्वः साधु यतः मरुषु साधवः यन्ति मरौ साधवः यन्ति मर्वः साधवः यन्ति मरुषु तरुः ययते साधुना तरुः ययते साधुभ्यं तरुः ययते साधुभिः तोरु ययेते साधुना तोरु ययेते साधुभ्यं तोरु ययेते साधुभिः तरवः ययन्ते साधुना तरवः ययन्ते साधुभ्यं तरवः ययन्ते साधुभिः तरुः यतः साधुना तरुः यतः साधुभ्यं तरुः यतः साधुभिः तोरु यतौ साधुना तोरु यतौ साधुभ्यं तोरु यतौ साधुभिः तरवः यतः साधुना तरवः यतः साधुभ्यं तरवः यतः साधुभिः तरुः यान्यः साधुना तरुः यान्यः साधुभ्यं तरुः यान्यः साधुभिः तोरु यानियौ साधुना तोरु यानियौ साधुभ्यं तोरु यानियौ साधुभिः तरवः यानियाः साधुना तरवः यानियाः साधुभ्यं तरवः यानियाः साधुभिः तरुः यायमानः अस्ति साधुना तरुः यायमानः अस्ति साधुभ्यं तरुः यायमानः अस्ति साधुभिः तोरु यायमानोस्तः साधुना तोरु यायमानोस्तः तोरयमानोस्तः साधुभिः तरवः याजमानः सन्ति साधुना तरवः याजमानः सन्ति साधुभ्यं तरवः याजमानः सन्ति साधुभिः साधुः यान् अस्ति तरुं साधुः यान् अस्ति तरु साधुः यान् अस्ति तरुन् साधु यन्तौ स्तः तरुं साधु यन्तौ स्तः तरु साधु यन्तौ स्तः तरुन् साधवः यन्तः सन्ति तरुं साधवः यन्तः सन्ति तरु साधवः यन्तः सन्ति तरुन् साधुः यातवान् तरुं साधुः यातवान् तरु साधुः यातवान् तरुन् साधु यातवन्त्यौ तरुं साधु यातवन्तौ तरु साधु यातवन्तौ तरुन् साधवः यातवन्तः तरुं साधवः यातवन्तः तरु साधवः यातवन्तः तरुन् समीचीनं, बहु समीचीनम्। इदानीम् अंकिता वदतु।
साधु जाति तरुण साधु जाति तरु साधु जाति तरुण जाति याति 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 साधु याति तरुम साधु याति तरुण साधु याति तरु साधु याति तरुण साधु यातः तरुण साधु यातः तरु साधु यातः तरुण साधवः यान्ति तरु साधवः यान्ति तरु साधवः यान्ति तरुण साधुः याति सेतुना साधु याति सेतुभ्यां साधु याति सेतुभिः साधु यातः तरुणा सेतुना साधु यात सेतुभ्यां साधु यात सेतुभिः साधवः यान्ति सेतुना साधवः यान्ति सेतुभ्यां साधवः यान्ति सेतुभिः साधु ददाति गुरवे साधु ददाति गुरुभ्यां साधु ददाति गुरुभ्यः साधु दत्तः गुरवे साधु दत्तः गुरुभ्यां साधु दत्तः गुरुभ्यः साधवः ददति गुरवे साधवः ददति गुरुभ्यां साधवः ददति गुरुभ्यः साधु आददाति गुरः साधु आददाति गुरुभ्यां साधु आददाति गुरुभ्यः साधु आदत्तः गुरो साधु आदत्तः गुरुभ्यां साधु आदत्तः गुरुभ्यः साधवः आददति गुरुभ्यां साधवः आददति गुरो साधवः आददाति गुरुभ्यां साधवः आददाति गुरुभ्यः साधुः यानं करोति तरोः साधु यानं करोति तरवः साधु यानं करोति तरुणाम् साधु यानं कुरुतः तरोः साधु यानं कुरुतः तरवः साधु यानं कुरुतः तरुणाम् साधवः यानं कुर्वन्ति तरो साधवः यानं कुर्वन्ति तरवः साधवः यानं कुर्वन्ति तरुणाम् साधुः जाति तरो साधु जाति मरो साधु जाति मरवः साधु जाति मरुषु साधु जातः मरो साधु जातः मरवः साधु जातः मरुषु साधवः यान्ति तरो साधवः यान्ति मरो साधवः यान्ति मरो साधवः यान्ति मरवः साधवः यान्ति
मरुषु तरु जायते साधुना तरु जायते साधुभ्यां तरु जायते साधुभिः तरु जायते साधुना तरु जायते साधुभ्यां तरु जायते साधुभिः तरवः जायन्ते साधुना तरवः जायन्ते साधुभ्यां तरवः जायन्ते साधुभिः तरुः यातः साधुना तरुः जातः साधुभ्यां तरुः जातः साधुभिः तरु जातौ साधुना तरौ जातौ साधुभ्यां तरौ जातौ साधुभिः तरवः जाताः साधुना तरवः जाताः साधुभ्यां तरवः जाताः साधुभिः तरु जानीयः साधुना तरु जानीयः साधुभ्यां तरु जानीयः साधुभिः तरु जानीयौ साधुना तरु जानीयौ साधुभ्यां तरु जानीयौ साधुभिः तरवः जानीयाः तरवः जानीयाः साधुना तरवः जानीयाः साधुभ्यां तरवः जानीयाः साधुभिः तरु यायुमानः साधुना तरु यायुमानः साधुभ्यां तरु यायुमानः साधुभिः तरु यायुमानौ साधुना तरु यायुमानौ साधुभ्यां तरु यायुमानौ साधुभिः तरवः यायुमानाः साधुना तरु यायुमानाः साधुभ्यां तरु यायुमानाः साधुभिः साधु जान अस्ति तरुं साधु जान अस्ति तरु साधु जान अस्ति तरुं साधु जानतौ जानतौ न यान्तौ यान्तौ साधु यान्तौ स्तः तरुं साधु यान्तौ स्तः तरु साधु यान्तौ स्तः तरुं साधवः जानतः सन्ति तरुं साधवः जानतः सन्ति तरु साधवः जानतः सन्ति तरुं साधु जातवान तरुं साधु जातवान तरु साधु जातवान तरुं साधु यातवन्तौ साधु यातवन्तौ तरुं साधु यातवन्तौ तरु साधु यातवन्तौ साधु जातवन्तौ तरुं साधवः
जातवन्तः तरुं साधवः जातवन्तः तरुं साधवः जातवन्तः तरुं। अस्तु, इदानीं दीपान्विता वदतु। साधु तरुं साधु याति तरु साधु याति तरु। साधु यातः तरुं साधु यातः तरु साधु यातः तरुं। साधवः यान्ति तरुं साधवः यान्ति तरुं साधवः यान्ति तरुं। साधु याति सेतुना साधु याति सेतुभ्यां साधु याति सेतुभिः। साधु यातः सेतुना साधु यातः सेतुभ्यां साधु यातः सेतुभिः। साधवः यान्ति सेतुना साधवः यान्ति सेतुभ्यां साधवः यान्ति सेतुभिः। साधु ददाति गुरवे साधु ददाति गुरुभ्यां साधु ददाति गुरुभ्यः। साधु दत्तः गुरवे साधु दत्तः गुरुभ्यां साधु दत्तः गुरुभ्यः। साधवः ददति गुरवे साधवः ददति गुरुभ्यां साधवः ददति गुरुभ्यः। साधु आददति गुरोः साधु ददाति गुरुभ्यां साधु आददति गुरुभ्यः। साधु आदत्तः साधु आदत्तः गुरुभ्यां साधु आदत्तः गुरुभ्यः। साधवः आददति गुरोः साधवः आददति गुरुभ्यां साधवः आददति गुरुभ्यः। साधु यानं करोति तरोः साधु यानं करोति तरवः साधु यानं करोति तरुषु। साधु यानं कुरुतः तरवः साधु यानं कुरुतः तरुः साधु यानं कुरुतः तरवः साधु यानं कुरुतः तरुषु। साधवः साधवः यानं कुर्वन्ति तरोः साधवः यानं कुर्वन्ति तरवः साधवः यानं कुर्वन्ति तरुषु। तत्रैव प्रमादः, तरुषु न साधु भवति, तरुषु न भवति, षष्ठी बहुवचनं खलु। साधु याति मरौ साधु याति दीपान्विता न श्रूयते वा? मर्वः साधु याति मरूणां। साधु यातः मरौ साधु यातः मनुषु। साधवः यान्ति मरौ साधवः यान्ति मर्वः साधवः यान्ति मरुषु।
तरुं तरुं यायते साधुना तरुं यायते साधुभ्यां तरुं तरुः यायते यायते साधुना साधुभ्यः तरुः यायते साधुभिः तरुं यायते प्रायेण श्रोतुं साधुना न तरुं शक्नोति यायते महाभाग। साधुभ्यां तरुं यायते साधुभिः अन्ये तरुं श्रोतुं शक्नुवन्ति वा मम यायन्ते शब्दं? साधुना तरुं यायन्ते साधुभ्यां तरुं यायन्ते साधुभ्यः देविका मम तरुं शब्दः श्रूयते वा? तरुं यातः श्रूयते। सा एव श्रोतुं न साधुना शक्नोति। तरुं यातः साधुभ्यां तरुं यातः साधुभिः स प्रमादं वदति तरु परन्तु अहं वदामि श्रोतुं न शक्नोति स। तरुं तरुं यातो तरुं विपण्डिता भगिनी श्रूयते वा? आं श्रूयते मम ध्वनिः श्रूयते इदानीम्? आं श्रूयते अस्तु, तत्र भवती श्रोतुं न शक्नोति स्म एतावत् पर्यन्तं। प्रमादः उच्यते कुत्रचित्, यथा तरुं यायते साधुना न भवति, तरुः यायते साधुना। भवत्या तरुं यायते साधुना इति पूर्वं सर्वम् उक्तं। सर्वत्र तरुः यायते साधुना इति स्यात्। पुनः साधुः तरुः स्यात्। पुनः साधुः यानं करोति तर्वोः, ततः परं बहुवचने साधुः यानं करोति तरूणाम् इति भवति। भवती साधुः यानं करोति तरुषु इति द्विः उक्तं। तत्रापि कश्चित् प्रमादः जातः। अस्तु अस्तु, ततः परं वदतु। वदतु, तप्रत्यययोगेन वदतु। तरुः यातः साधुना तरुः यातः साधुभ्यां तरुः यातः साधुभिः तरु यातौ साधुना तरु यातौ साधुभ्यां तरु यातौ साधुभिः तरवः यातः तरवः यातौ तरवः यान्ति याताः। याताः तरवः याताः साधुना तरवः याताः साधुभ्यां तरवः याताः साधुभिः तरुः यान्यः साधुना तरुः यान्यः साधुभ्यां तरुः यान्यः साधुभिः तरु यान्यो साधुना तरु यान्यो साधुभ्यां तरु यान्यो साधुभिः तरवः यान्याः साधुना तरवः यान्याः साधुभ्यां तरवः यान्याः साधुभिः तरु यायमानः अस्ति साधुना तरुः
यायमानः अस्ति साधुभ्यां तरुः यायमानः अस्ति साधुभिः तरु यायमाने स्तः साधुना तरु यायमाने स्तः तरु तरु यायमाने न भवति। तरु शब्दः किं तरु लिङ्गः? तरु शब्दस्य लिङ्गं किं? पुल्लिङ्गः। तर्हि यायमानः तत्र किं भवति पुनः? यायमानः यायमानो। यायमानो सम्यक्। इदानीं वदतु। तरु यायमानो साधुना तरु यायमानो साधुभ्यां तरु यायमानो साधुभिः तरवः यायमानाः साधुना तरवः यायमानाः साधुभ्यां तरवः यायमानाः साधुभिः तरुः यान् अस्ति साधुना तरु साधु यान् अस्ति तरु साधु यान् अस्ति तरु साधु यान् अस्ति तरु साधवः यान् साधु यान् स्तः तरु साधु यान् स्तः तरु साधु यान् साधु स्तः साधु द्विवचनं खलु? द्विवचनम् उच्यते वा? तर्हि साधु एकवचने साधुः यान् अस्ति तरुमिति जातम्। द्विवचने यान् तस्य द्विवचने किं भवति? यान् यान्तौ साधु यान्तौ स्तः तरुमिति वक्तव्यम्। साधु यान्तौ स्तः तरु साधु यान्तौ स्तः तरु साधु यान्तौ स्तः तरु साधवः यान्तः सन्ति तरु साधवः यान्तः सन्ति तरु साधवः यान्तः सन्ति तरु साधु यातवान् तरु साधु यातवान् तरु साधु यातवान् तरु साधु यातवान् तरु साधु यात यातु द्विवचने किं भवति? साधु यातवन्त्यौ साधु वन्तौ यातवन्तौ यातवन्तौ। तरु साधु यातवन्तौ तरु साधु यातवन्तौ तरु साधवः यातवन्तः तरु साधवः यातवन्तः तरु साधवः यातवन्तः तरु समीचीनम्। इदानीं पश्यतु, इतः परं यदस्ति दारु इत्यादिकं तत् किञ्चित् कठिनमस्ति, किञ्चित् जटिलमस्ति। अस्माभिः नाम मया पुनः देविकया सुपर्णया पूर्वस्मिन् दिवसे तदुक्तमस्ति। तत् किञ्चित् जटिलमस्ति, यतोहि तत्र उकारान्त नपुंसकलिङ्गशब्दस्य प्रयोगः अस्ति। सः शब्दः अस्माभिः प्रायेण बहुलतया न प्रयुज्यते। এখানে উকারান্ত নপুংসকলিঙ্গ শব্দের প্রয়োগ করা হয়েছে, তো দারু, বস্তু, বস্তু এইসব শব্দের প্রয়োগ করা হয়েছে। আর যেহেতু আমরা সাধারণত এই উকারান্ত নপুংসকলিঙ্গ শব্দের প্রয়োগ করি না, সেই কারণে কিন্তু এটা একটু কঠিন আছে। অনেকটা ভেবে চিন্তে ঠিকঠাক করে বলতে হবে। ঠিক আছে? তোমরা যারা মানে আগের দিন যারা ছিলে না, জয়শ্রী, অঙ্কিতা, দীপান্বিতা,
তোমরা মন দিয়ে এটা একটু শোনো। আজকে দেবিকা আর সুপর্ণা দুজনেই এটা একবার করে বলবে, তোমরা মন দিয়ে শোনো, ঠিক আছে? এটা কিন্তু একটু কঠিন হয়ে যায়, বারবার বলছি। মন দিয়ে শোনো, শুনে কি বলছে এটা ভালো করে শোনো, বাড়িতে গিয়ে অভ্যাস করতে হবে। আর পরের দিন আমি প্রথমেই এই 108টা বাক্য তোমার তিনজনকে জিজ্ঞাসা করবো। কঠিন আছে, এটা ভালো করে মন দিয়ে শোনো, ঠিক আছে? ব্যাস, তো দেবিকা বলো তো। स्पष्टतया सम्यक्तया स्पष्टतया वदतु, अस्तु? आम्, वदतु। दारूपणते वस्तु दारूपणते वस्तूनि दारूपणते वस्तूनि दारूणि पनेते वस्तु दारूणि पनेते वस्तूनि दारूणि पनेते वस्तूनि दारूणि पनन्ते वस्तु दारूणि पनन्ते वस्तूनि दारूणि पनन्ते वस्तूनि दारू पनते वसुना दारू पनते वसुभ्यां दारू पनते वसुभिः दारूणि पनेते वसुना दारूणि पनेते वसुभ्यां दारूणि पनेते वसुभिः दारूणि पनन्ते वसुना दारूणि पनन्ते पश्यतु, किञ्चित् तिष्ठतु। रूपं किमस्ति? दारु, दारुणी, दारूणि। दारूणि तत्र उच्चारणभेदः कर्तव्यः। भवत्याः दारूणि द्विवचनं पुनः बहुवचनं समानं श्रूयते, अस्तु? किञ्चित् उच्चारणभेदः कर्तव्यः। वदतु। कुत्र वदतु भवती दारुणी इति वदति खलु? दारुणी पणेते वस्तु, दारुणी पणेते वस्तूनि, दारुणी पणेते वस्तूनि इति उक्तं। पुनः दारूणि पणन्ते इति भेदः। दारूणि तदपि दारुणी इति वत् श्रूयते। वदतु। प्रथमात् वदति वा প্রথমা দ্বিতীয় উভয়ত্র দুটো জায়গাতেই ওই যে দারুণী দারুণী দুটো যে রূপ আছে, ওই রূপ দুটোর মধ্যে যেন উচ্চারণটার যে একটা ভেদ আছে ওটা যেন বোঝা যায় যখন বলা হচ্ছে। दारू पणते वसुना दारू पनते वसुभ्यां दारू पनते वसुभिः दारूणि पनेते वसुना दारूणि पनेते वसुभ्यां दारूणि पनेते वसुभिः दारूणि पनन्ते वसुना दारूणि पनन्ते वसुभ्यां दारूणि पनन्ते वसुभिः समीचीनं समीचीनं, इदानीं सम्यक् जातं। वदतु। दारू ददाति वसुने वास्तुने दारू ददाति वास्तुभ्यां दारू ददाति वास्तुभ्यां दारू वास्तुभ्यः वास्तुभ्यः दारूणि दत्तः वास्तुने दारूणि दत्तः वास्तुभ्यां दारूणि दत्तः वास्तुभ्यः दारूणि ददति वास्तुने दारूणि ददति वास्तुभ्यां दारूणि ददति वास्तुभ्यः दारू आददाति
वास्तोः दारु आददाति वास्तुभ्यां वास्तोः न भवति, वास्तुनः भवति। वास्तुनः क्षम्यतां हम्म। वास्तुनः दारु आददाति वास्तुनः दारु आददाति वास्तुनोः दारु आददाति वास्तुनोः वास्तुभ्यां वास्तुभ्यः दारूणि दत्तः दारूणि दत्तः आदत्तः वास्तुभ्यां दारूणि आदत्तः वास्तुभ्यः आददति दारूणि आददति वास्तुभ्यां दारूणि आददति वास्तुभ्यः दारु पननं करोति वास्तुनः दारु पननं करोति वास्तुनोः दारु पननं करोति वास्तूनां दारूणि पननं कुरुतः वास्तुनोः दारूणि पननं करोति वास्तुनोः दारूणि पननं कुरुतः वास्तूनां दारूणि पननं कुर्वन्ति वास्तुनोः दारूणि पननं कुर्वन्ति वास्तुनोः दारूणि पननं कुर्वन्ति वास्तूनां दारू पननं करोति वास्तूनि दारू पननं करोति वास्तुनोः दारू पननं करोति वास्तुषु दारूणि पननं करोति वास्तूनि दारूणि पननं करोति वास्तुनोः दारूणि पननं कुरुतः वास्तुनोः दारूणि पननं कुरुतः वास्तुषु दारूणि पननं कुर्वन्ति वास्तूनि दारूणि पननं कुर्वन्ति वास्तुनोः दारूणि पननं कुर्वन्ति वास्तुषु वस्तु मन्यते दारुणा वस्तु मन्यते दारुभ्यां वस्तु मन्यते दारुभिः वस्तूनि मन्यते दारुणा वस्तूनि मन्यते दारुभ्यां वस्तूनि मन्यते दारुभिः वस्तूनि पन्यन्ते दारुणा वस्तूनि पन्यन्ते दारुभ्यां वस्तूनि पन्यन्ते दारुभिः वस्तु वनितं दारुणा वस्तु वनितं दारुभ्यां वस्तु वनितं दारुभिः वस्तूनि वनिते दारुणा वस्तूनि वनिते दारुभ्यां वस्तूनि वनिते दारुभिः वस्तूनि वनितानि दारुणा वस्तूनि वनितानि दारुभ्यां वस्तूनि वनितानि दारुभिः
वस्तु वस्तु पननीयम दारुणा वस्तु पननीयम दारुभ्याम वस्तु पननीयम दारुभिः वस्तूनि पननीये दारुणा वस्तूनि पननीये दारुभ्याम वस्तूनि पननीये दारुभिः वस्तूनि पननीयानि दारुणा वस्तूनि पननीयानि दारुभ्याम वस्तूनि पननीयानि दारुभिः वस्तु पण्यमानम् अस्ति दारुणा वस्तु पण्यमानम् अस्ति दारुभ्यां वस्तु पण्यमानम् अस्ति दारुभिः वस्तूनि पण्यमानम् स्तः पण्यमाने स्तः दारुणा वस्तूनि पण्यमाने स्तः दारुभ्यां वस्तूनि पण्यमाने स्तः दारुभिः वस्तूनि पण्यमानाः अस्ति पण्यमानानि अस्ति दारुणा वस्तूनि पण्यमानानि सन्ति दारुभ्यां वस्तूनि पण्यमानानि सन्ति दारुभिः दारु पण्यमानम् अस्ति अच्छा वस्तु दारु पण्यमानम् अस्ति दारु पण्यमानम् अस्ति वस्तूनि दारु पण्यमानम् अस्ति वस्तूनि दारूनि पण्यमाने अस्ति स्तः वस्तु दारूनि पण्यमाने स्तः जस्ट पश्यतु अत्र पण्यमाने न पणमाने अत्र यकारः नास्ति खलु पणमाने आम् दारूनि पणमानम् अस्ति वस्तूनि क्षम्यतां दारूनि पणमाने स्तः वस्तु दारूनि पणमाने स्तः वस्तूनि दारूनि पणमाने स्तः वस्तूनि दारूनि पणमानानि सन्ति वस्तु दारूनि पणमानानि सन्ति वस्तूनि दारूनि पणमानानि सन्ति वस्तूनि दारू पणितवत् वस्तु दारू पणितवत् वस्तूनि दारू पणितवत् वस्तूनि दारूनि पणितवत्यो वस्तु दारूनि पणितवत्यो वस्तूनि दारूनि फुल प्रमादः भवति द्विवचने किं भवति पणितवत् पणितवती पणितवन्ति पणितवत्यु इति तु स्त्रीलिङ्गे भवति दारूनि पणितवती वस्तु दारूनि पणितवती वस्तूनि दारूनि पणितवती वस्तु दारूनि पणितवन्ति वस्तु दारूनि पणितवन्ति वस्तूनि दारूनि पणितवन्ति वस्तु
सम्पन्नं भवति महोदय। आम् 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 अस्तु सम्यक् दृष्टं कथम् इदानीम् इदं कठिनमस्ति एतादृशं कठिनमस्ति इदं पुनः शृणोतु एकवारं सुपर्णा वदतु पुनः शृणोतु सम्यक्तया सुपर्णा वदतु दारूपणते वस्तु दारूपणते वस्तूनि दारूपणते वस्तूनि दारूनि पणेते वस्तु दारूनि पणेते वस्तूनि दारूनि पणेते पणेते वस्तूनि दारूनि पणन्ते वस्तु दारूनि पणन्ते वस्तूनि दारूनि पणन्ते वस्तूनि दारू पणते वसुना दारू पणते वसुभ्यां दारू पणते वसुभिः दारूनि पणेते वसुना दारूनि पणेते वसुभ्यां दारूनि पणेते वसुभिः दारूनि पणन्ते वसुना दारूनि पणन्ते वसुभ्यां दारूनि पणन्ते वसुभिः दारू ददाति वास्तुने दारू ददाति वास्तुभ्यां दारू ददाति वास्तुभ्यः दारूनि दत्तः वास्तुने दारूनि दत्तः वास्तुभ्यां दारूनि दत्तः वास्तुभ्यः दारूनि ददति वास्तुने दारूनि ददति वास्तुभ्यां दारूनि ददति वास्तुभ्यः दारू आ ददाति वास्तुनः दारू आ ददाति वास्तुभ्यां दारू आ ददाति वास्तुभ्यः दारूनि आदत्तः वास्तुनः दारूनि आदत्तः वास्तुभ्यां दारूनि आदत्तः वास्तुभ्यः दारूनि आ ददति वास्तुनः दारूनि आ ददति वास्तुभ्यां दारूनि आ ददति वास्तुभ्यः दारू पणनं करोति वस्तुनः दारू पणनं करोति वस्तुनः दारू पणनं करोति वस्तूनां दारूनि पणनं कुरुतः वस्तुनः दारूनि पणनं कुरुतः वस्तुनः दारूनि पणनं कुरुतः वस्तूनां दारूनि पणनं कुर्वन्ति वस्तुनः दारूनि पणनं कुर्वन्ति वस्तुनः दारूनि पणनं कुर्वन्ति वस्तूनां दारू पणते वास्तूनि दारू पणते वास्तुनः दारू पणते वास्तुषु दारूनि पणेते वस्तूनि दारूनि पणेते वस्तुनः दारूनि पणेते वास्तुषु दारूनि पणन्ते वास्तूनि दारूनि पणन्ते वास्तुनः दारूनि पणन्ते वास्तुषु वस्तु पण्यते दारुणा वस्तु पण्यते दारुभ्यां वस्तु पण्यते दारुभिः वस्तुनि पण्यते दारुणा वस्तुनि पण्यते दारुभ्यां वस्तुनि पण्यते दारुभिः वस्तूनि पण्यन्ते दारुणा वस्तूनि पण्यन्ते दारुभ्यां वस्तूनि पण्यन्ते दारुभिः वस्तु पणितं दारुणा वस्तु पणितं दारुभ्यां वस्तु पणितं दारुभिः वस्तूनि पणिते दारुणा वस्तूनि पणिते दारुभ्यां वस्तूनि पणिते दारुभिः वस्तूनि पणितानि दारुणा वस्तूनि पणितानि दारुभ्यां वस्तूनि पणितानि दारुभिः वस्तु पणनीयं दारुणा वस्तु पणनीयं दारुभ्यां वस्तु पणनीयं दारुभिः वस्तूनि पणनीये दारुणा वस्तूनि पणनीये दारुभ्यां वस्तूनि पणनीये दारुभिः वस्तूनि पणनीयानि दारुणा वस्तूनि पणनीयानि दारुभ्यां वस्तूनि पणनीयानि दारुभिः वस्तु पण्यमानम् अस्ति दारुणा वस्तु पण्यमानम् अस्ति दारुभ्यां वस्तु पण्यमानम् अस्ति दारुभिः वस्तूनि पण्यमाने स्तः दारुणा वस्तूनि पण्यमाने स्तः दारुभ्यां वस्तूनि पण्यमाने स्तः दारुभिः वस्तूनि पण्यमानानि सन्ति दारुणा वस्तूनि पण्यमानानि सन्ति दारुभ्यां वस्तूनि पण्यमानानि सन्ति दारुभिः दारू पण्यमानम् अस्ति वस्तु दारू पण्यमानम् अस्ति वस्तूनि
दारुपणमानमस्ति वस्तूनि दारूणि पणमाने स्तः वस्तु दारूणि पणमाने स्तः वस्तूनि दारूणि पणमाने स्तः वस्तूनि दारूणि पणमानानि सन्ति वस्तु दारूणि पणमानानि सन्ति वस्तूनि दारूणि पणमानानि सन्ति वस्तूनि दारूपणितवाद वस्तु दारूपणितवाद वस्तूनि दारूपणितवाद वस्तूनि दारूणि पणितवती वस्तु दारूणि पणितवती वस्तूनि दारूणि पणितवती वस्तूनि दारूणि पणितवन्ति वस्तु दारूणि पणितवन्ति वस्तूनि दारूणि पणितवन्ति वस्तूनि। बहु समीचीनम् उक्तम्। अस्तु, अन्याभिः तिसृभिः अग्रिमे वर्गे इदं वक्तव्यमस्ति। सर्वे गृहे सम्यक्तया अभ्यासं कुर्वन्तु। पुनः योषित् शब्दः भगवत् शब्दः, एतत् शब्दद्वयमपि कण्ठस्थीकर्तव्यम्। सुपर्णा पुनः देविका भवत्योः अपि शब्दकण्ठस्थीकरणं सम्यक्तया न जातम् इति दृष्टमद्य। भवतीभ्यामपि सम्यक्तया एतत् शब्दद्वयं कण्ठस्थीकर्तव्यम्। परस्मिन् दिवसे योषित् इत्यनेन पुनः भगवत् इत्यनेन यानि वाक्यानि भवन्ति तानि वयं पठामः। अद्यतनः वर्गः अत्रैव समाप्यते। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।